श्रीदेवकृतलक्ष्मीस्तोत्रम् क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यञ्च निष्फलम् सर्वसंपत्स्वरूपात्वं सर्वेषां सर्वरूपिणीं राशेश्वर्यधिदेवीत्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वतीत्वञ्च क्षीरोदे सिन्धुकन्यका महालक्ष्मीश्च स्वर्गे त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीः देवदेवी सरस्वती गंगा च तुलसी त्वञ्च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवी त्वं गोलोके राधिका स्वयं राशि राशेश्वरी त्वञ्च बृंदा बृंदावने वने कृष्णप्रिया त्वं भाण्डीरे चंद्रा चंदनकानने विरजा चंपकवने शतश्रृंगे च सुंदरी पद्मावती पद्मवने मालती मालती वने कुंददंती कुंदवने सुशीला केतकी वने कदंबमाला त्वं देवी कदंबकानने पिचा राजलक्ष्मीः राजगेः गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वा देवताः सर्वाः मुनयो मनवस्तथा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्यां अतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वरां अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभते श्रियं हतबन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत्कीर्तिं प्रतिष्ठाञ्च लभेद्ध्रुवं सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनम् हर्षानन्दकरं शश्वद्धर्ममोक्षसुहृत्प्रदं देवकृतं श्रीलक्ष्मीस्तोत्रं सम्पूर्णम् श्रीर्लक्ष्मीकल्याणी कमला कमलालया पद्मा मामकचेतः सद्मनिहृत्पद्मे वसतु विष्णुना साकम् तत्सदों श्रीमतिपदैः चतुर्भ्यश्चतुरागमैः चतुर्मुखस्तुता मह्यम् इन्दिरेष्टं प्रयच्छत् सच्चित्सुखत्रयी मूर्तिः सर्वपुण्यफलात्मिका सर्वेश महिषी मह्यमिन्दिरेष्टं प्रयच्छत् विद्यावेदान्तसिद्धान्तविवेचनविचारजा विष्णुस्वरूपिणी मह्यमिन्दिरेष्टं प्रयच्छत् तुरीयाद्वैतविज्ञानसिद्धिसत्तास्वरूपिणी सर्वतत्त्वमयी मह्यमिन्दिरेष्टं प्रयच्छत् वरदाभयदाम्भोजधरपाणि चतुष्टय वागीशजननी मह्यमिन्दिरेष्टं प्रयच्छत् रेचकैः पूरकैः पूर्णकुम्भकैः पूतदेहिभिः मुनिभिर्भाविता मह्यमिन्दिरेष्टं प्रयच्छत् नीत्यक्षरमुपासन्तो यत्प्रपादेन सन्ततिं कुलस्य प्राप्नुयुर्मह्यमिन्दिरेष्टं प्रयच्छत् यन्त्रमन्त्रक्रियासिद्धिरूपा सर्वसुखात्मिका यजनादिमये मह्यमिन्दिरेष्टं प्रयच्छत्
भगवत्यच्युते विष्णावनन्ते नित्यवासिनी भगवत्यमला मह्यमिन्दिरेष्टं प्रयच्छत् गोविप्रवेदसूर्याग्निगङ्गा बिल्वसुवर्णगा सालग्राममयी मह्यमिन्दिरेष्टं प्रयच्छत् देवता देवतानां च क्षीरसागरसम्भवा कल्याणी भार्गवी मह्यम् इन्दिरेष्टं प्रयच्छत् वक्ति यो वचसा नित्यं सत्यमेव न चानृतं तस्मिन् यारमते मह्यमिन्दिरेष्टं प्रयच्छत् स्यमन्तकारिमणयो यत्प्रसादांशकांशकाः अनन्तविभवा नित्यम् इन्दिरेष्टं प्रयच्छत् धीराणां व्यासवाल्मीकि पूर्वाणां वाचकं तपः यत्प्राप्तिफलकं मह्यमिन्दिरेष्टं प्रयच्छत् महानुभावैर्मुनिभिः महाभागैस्तपस्विभिः आलान्ध्यप्रार्थिता मह्यम् इन्दिरेष्टं प्रयच्छत् हिमाचलसुता वाणी सख्यसौभाग्यलक्षणा यामूलप्रकृतिर्मह्यम् इन्दिरेष्टं प्रयच्छत् धिया भक्त्याभिया वाचा तपःशौचक्रियार्जवैः सद्भिः समर्चिता मह्यमिन्दिरेष्टं प्रयच्छत् योगेन कर्मणा भक्त्या श्रद्धया श्रीः समाप्यते सत्यशौचपरैर्मह्यमिन्दिरेष्टं प्रयच्छत् योगक्षेमौ सुखादीनां पुण्यजानां निजार्थिने ददाति ददया मह्यमिन्दिरेष्टं प्रयच्छत् न शरीराणि चेतांसि करणानि सुखानि च यदधीनानि सा मह्यमिन्दिरेष्टं प्रयच्छत् प्रज्ञाम् आयुर्बलं वित्तं प्रजाम् आरोग्यमीशतां यशः पुण्यं सुखं मह्यम् इन्दिरेष्टं प्रयच्छत् चोरारिव्यालरोगर्ण ग्रहपीडानिवारिणी अनीतिरभयं मह्यमिन्दिरेष्टं प्रयच्छत् दयामाश्रितवात्सल्यं दाक्षिण्यं सत्यशीलतां नित्यं यावहते मह्यम् इन्दिरेष्टं प्रयच्छत् या देव्यव्याजकरुणा या जगज्जननी रमा स्वतन्त्रशक्तिर्या मह्यम् इन्दिरेष्टं प्रयच्छत् ब्रह्मण्यः सुब्रह्मण्योक्तां गायत्र्यक्षरसंहिताम् इष्टसिद्धिर्भवेन्नित्यं पठतां इन्दिरां स्तुतिम् श्रीदेवकृतलक्ष्मीस्तोत्रम् क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते।